ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ चतुर्दशोऽध्याय। श्रीभगवानुवाच यज्ञत्वा सर्वे मननशीलमनुष्याः परां शान्ति प्राप्तस्तत् सम्पूर्णज्ञानानामुत्तमम् परं ज्ञानं पुनः पुनः प्रवक्ष्यामि। तस्य ज्ञानस्य पुनः को महिमा भगवन् तज्ज्ञानमाश्रित्य मनुष्य मम साधर्मे प्राप्ता अर्थान् मम साम्यं प्राप्ता तस्ते मा स्वर्गेऽपि नोपजायन्ते मा प्रलयेऽपि च व्यथां न प्राप्नुवन्ति। मा स्वर्गे प्राणिन केन प्रकारेणोपजायन्ते भारत ममाद्या प्रकृति प्राणिनाम् उत्पत्तिस्थानम् च तस्यां जीवनरूपं चेतनरूपं कर्म स्थापयामि यत् सर्वाणि भूतानि जायन्ते तु हे कौन्तेय नानायोनिषु यावन्त प्राणिन उत्पद्यन्ते तेषां सर्वेषां मातृस्थाने उत्पत्तिस्थाने ममाद्यां प्रकृतिबीजस्थाने पितृस्थाने चाहमस्मि। त्वं सर्वेषां जीवानां पितासि तथापि ते जीवा बन्धने कथं पतन्ति। हिमवावो सत्त्वं रजस्तमम् इति प्रकृतिजन्यगुणाः सन्ति परन्तु संज्ञेनैव त्रयो गुणा अविनाशिनं देहिनं देहे निबन्धति। सत्त्वगुणस्य किं स्वरूपं सजकेन प्रकारेण देहिनं देहे निबन्धाति भगवन् निष्पाप अर्जुन। तेषु त्रिषु गुणेषु सत्त्वगुणो निर्मलतत्त्वा प्रकाशको निर्विकारश्च परन्तु सुख शक्त्या ज्ञान शक्त्या चित्तहीनं देहे बन्धाति। रजोगुणस्य किं स्वरूपं सजदेन देहे केन प्रकारेण बन्धाति। हे कुन्तीनन्दन कृष्णा शक्ति उत्पादकं रजोगुणं रागस्वरूपं विद्धि स च कर्मा शक्त्या देहिनो ते निबन्धति। तमोगुणस्य किं स्वरूपं सजदेन देहे केन प्रकारेण बन्धाति। हे भरतवंशी अर्जुन तमोगुणम् अज्ञानजन्यं सर्वदेहिनां मोहकं च विद्धि स च प्रमाद आलस्य निन्द्राभिदेहिन देहे निबन्धति। बन्धनात् पूर्वं त्रयो गुण किं कुर्वन्ति भगवन्। हे भारत सत्वगुण सुखी रजगुणश्च कर्माणि संयोजन्ये तथा तमोगुणो ज्ञानमावृत्य प्रमादे संयोज्ये मनुष्ये स्वाधिकारं स्थापयन्ति। त्रयाणां गुणानां मध्ये एकाकी एको गुण स्वाधिकारं कथं स्थापयति भगवन्। हे भरतवंशोद्भवार्जुन रजस्तमश्चास्मि भूयं पराजित्यं सत्त्वं वर्धते सत्त्वं तमश्चाभिभूय रजो वर्धते सत्त्वं रजश्चाभिभूयं तमो यदति। दुर्विद्यश्च सत्त्वगुणस्य कानि लक्षणानि यदास्मिन् मनुष्य शरीरे सर्वेन्द्रियस्यो अन्तःकरणे च स्वचिता ज्ञानशक्ति च विकसिते भवतस्तदा जानीहि विवृद्धिं सत्त्वमितिम् इति यदि तस्मिन् रजसा कानि लक्षणानि। हे भरतश्रेष्ठ यदान्तःकरणे धनादीनां लोभो भोगं संग्रहमुद्दिश्य च नवकर्मणामारम्भो शान्ति स्पृहादयो वृतयो प्रवृद्धास्तदा जानी रजो वृद्धि गतिमिति।
प्रविद्येष तमसं कानि लक्षणानि हे कुरुनन्दन यदेन्द्रियस्त्वन्त हे कुरुनन्दन यदेन्द्रियस्वन्तस्करणे च स्वच्छता विवेकशक्ति न भवति मनुष्य कार्यकर्तुमना न भवति मनुष्य कार्यं कर्म न करोत्या कार्य च करोत्यन्तस्करणमोह आच्छादयति तदा मोहादिषु वृत्तिषु वृद्धिं गतासु विद्धिं त्वं वृद्धिं गतं तमेति गुणेषु तत्कालिकेषु वर्धमानेषु यदि कश्चिन्म्रियेत तदा तस्य का गतिर्भवति सत्त्वगुणे प्रवृत्ते मृतं पुण्यकर्मकारिणम् उत्तम लोकान् प्राप्नोति रजसि प्रवृत्ते मृतो मनुष्यसि जायते तमसि प्रवृत्ते मृत पशुपक्षादि मूढयोनिषु जायते यदि गुणैरातादृशीं गतिं कथं भवति तथा हि गुणानां यादृशो वृत्तयो भवन्ति तदनुसारेणैव कर्माणि भवन्ति अत सात्विककर्माणो निर्मलफलं राजसकर्मणं फलं दुःखं तामसकर्मणाश्च फलम् अज्ञानं मूढता भवति तात्पर्ये मे तत् यथा सत्त्वादि गुणवृत्तीनां फलं भवति तथैव सात्विकादिकर्माणामपि फलं भवति वृत्तीनां कर्मणां च मूले किमस्ति त्रयो गुणाः सन्ति सत्त्वज्ञान संजायति रजसो लोभो भवति तमसश्च प्रमादो मोहज्ञान चोत्पद्यन्ते एतेषां गुणानां प्रधानेन प्राणिनां कां गते भवति भगवन् सत्त्वगुणस्थिता स्वर्गादिलोकान् गच्छन्ति रजसि स्थिता मनुष्यलोके जायन्ते निन्दनीय तमोगुणस्थिता अधो नरकादिषु गच्छन्ति आकास्त्वा प्राप्नोति यो जायमानेषु कर्मसु गुणेभ्यो अन्यं कर्तारं न मन्यते स्वयं आत्मानं गुणातीतमनुभवति स मत्स्वरूपं प्राप्नोति तथा स विवेकी मनुष्यो देहोत्पादकानेक तां स्त्रीन् गुणा तित्य जन्म मृत्यु वृद्धावस्था रूप दुःखै विमुक्तो अमृत तत्त्वमनु अभवति अर्जुनोवाच हे प्रभो यत स्त्रीभिर्गुणैरहितो मनुष्य किं लक्षणो युक्तो भवति श्रीभगवानुवाच हे पाण्डव सत्त्वगुणस्य प्रकाशिकायां रजोगुणस्य प्रवृत्तो तमस्य मोहनात्मिकायां प्रवृत्ता वागतयां ये देशं न करोति तासु च नगतासु ता गच्छेति ता नेच्छेति यशोदासी नवतिष्ठति स गुणैः विचाल्यते किन्तु गुणेवं गुणेषु वर्तन्तम् इति भवनं स्वयं चेष्टारहित स्वसंस्वरूपम् एव तिष्ठति गुणातीतमनुष्यं किमाचारिति भगवान् सुसमर्थपूर्वकमाचारति युधिरो मनुष्ये स्वस्वरूपो निरन्तरं तिष्ठति तथा सुखदुःखे लोष्टपाषाणे सुवर्णे च सम इन्द्रियाणां प्रियो नाम्नो निन्दास्तुल्यं शरीरस्य च न मानापमानयो शत्रुमित्रयो पक्षे च समतिष्ठति यस्तं फलासक्त्या नूतनं कर्म नारवते स गुणातीतम् उच्यते किनोपायेन मनुष्यो गुणातीतो भवेत् यो मनुष्योऽपि चारिण्या भक्त्या मामेव भजसि स एतान् त्रिगुणान् अतिक्रम्य ब्रह्म प्राप्ते पात्रं भवति भक्तिं तु कुर्यात् भवत्
पात्रं च भवेत् ब्रह्म प्राप्तेरे तत्कथं भगवन् भ्रात ब्रह्मणो विनाशो अमृतस्य सनातनधर्मस्यैकान्तिक सुखस्य शास्त्रयोमेवा मेवार्थाद्येतानि शास्त्रयोमेवार्थाद्येतानि सर्वाणि ममैव नामानि ओम तत्सदिति श्रीमद् भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे गुणत्रय विभागयो नाम चतुर्दशो अध्याय ओम श्री परमात्मने नमो नमः।